वायुपुराणम् उत्तरार्धम् 38 मन्वन्तर निसर्गवर्णनम्। श्रुत्वा पादं तृतीयन्तो क्रान्तं सोतेन धीमता ततश्चतुर्थं पप्रच्युः पादं वै ऋषि सत्तमाः। ऋषय ऊचुः पादक्रान्तस्तृतीयोऽयं मनुषङ्गेन यस्त्वया चतुर्थं विस्तरात् पादं संहारं परिकीर्तय। मन्वन्तराणि सर्वाणि पूर्वाण्येव परैः सह सप्तर्षि मामथैतेषां साम्प्रतस्यान्तरे मनोः। विस्तरावयवञ्चैव निसर्गस्य महात्मनः विस्तरेणानुपूर्व्या च सर्वमेव ब्रवीहि मे। सोत उवाच भवतां कथयिष्यामि सर्वमेतद्यथा तथम्। पादं त्विमं ससंहारं चतुर्थं मुनिसत्तमाः। मनोर्वैवस्वतस्येमं साम्प्रतस्य महात्मनः विस्तरेणानुपूर्व्या च निसर्गं शृणोतद्विजाः। मन्वन्तराणां संक्षेपं भविष्यै सह सप्तभिः प्रलयं चैव लोकानां ब्रुवतो मे निबोधत। एतानि युक्तानि वै सम्यक् सप्तसु वै मया मन्वन्तराणि संक्षेपात् शृणोतानागतानि मे। सावर्णस्य प्रवक्ष्यामि मनोर्वैवस्वतस्यः भविष्यस्य भविष्यन्ति समासात्तु निबोधत। अनागताश्च सप्तैव स्मृतास्त्विह महर्षयः कौशिको घालवश्चैव जामदग्न्यश्च भार्गवः। द्वैपायनो वसिष्ठश्च कृपशारद्वतस्तथा आत्रेयो दीप्तिमांश्चैव ऋष्यः शृङ्गस्तु काश्यपः। भारद्वाजस्तथा द्रोणीरश्वत्थामा महायशाः। एते सप्त महात्मानो भविष्या परमर्षयः। सुतपाश्चामिताभाश्च सुकाश्चैव गणास्त्रयः। तेषां गणास्तु देवानाम् एकैको विंशतिः स्मृतः। नामतस्तु प्रवक्ष्यामि निबोधध्वं समाहिताः। ऋतस्तपश्च शुक्रश्च द्युर्ज्योते प्रभाकरो। प्रभासो भासकृद्धर्मस्तेजो रश्मिर्ऋतुर्विराट्। अर्चिष्मान् द्योतनो भाणोर्यशः कीर्तिर्बुधो धृतिः। विंशतिसुतपाह्येते नाम विपरिकीर्तिताः। प्रभुर्विभुर्विभासश्च जेताहन्तारिहारितुः। सुमतिप्रमतिर्दीप्तिः समाख्यातो महो महान्।
देहो मुनिर्नयो ज्येष्ठः समः सत्यश्च विश्रुतः इत्येते ह्यमिताभास्तो विंशति परिकीर्तिताः दमो दाता विदः सोमो वित्तवैद्यो यमो निधिः होमं हव्यं हुतं दानं देयं दाता तपःशमः ध्रुवं स्थानं विधानं च नियमश्चेति विंशतिः मुख्या ह्येते समाख्याताः सावर्णे प्रथमेन्तरे मारीचस्यैव ते पुत्राः कश्यपस्य महात्मनः साम्प्रतस्य भविष्यन्ते सावर्णस्यान्तरे मनोः तेषामिन्द्रो भविष्यस्तो बलिर्वैरोचनः पुरा वीरवांश्चावरीयांश्च निर्मोहः सत्यवाक्कृति चरिष्णो राज्यो विष्णुश्च वाचः सुमतिरेव च सावर्णस्य मनोपुत्रा भविष्यन्ति न वैवतो न वचान्येषु वक्ष्यामि सावर्णेश्चान्तरेषु वै सावर्णमनवश्चान्ये भविष्या ब्रह्मणसुताः मेरुः सावर्णिनस्ते वै दृष्टा ये दिव्यदृष्टिभिः दक्षस्य ते हि दौहित्राः प्रियाया दुहितुः सुताः महता तपसा युक्ता मेरुपृष्ठे महोजसः ब्रह्मादिभिस्ते जनिता दक्षेणैव च धीमता महर्लोकगता वृत्य भविष्या मेरुमाश्रिताः महाभावात्तु ते पूर्वं जज्ञिरे चाक्षुषेन्तरे ऋषय ऊचुः दक्षेण जनिता पुत्राः कन्यायामात्मनः कथं भवेत् ब्रह्मणश्चैव धर्मेण च महात्मनः सुतवाच अत भविष्यान् वक्ष्यामि सावर्णमनवस्तु ये तेषां जन्म प्रभावं च नमस्कृत्य प्रचेतसे वैवस्वते ह्युपस्पृष्टे किञ्चिच्चिष्टे च चाक्षुषे जज्ञिरे मनवस्तेः भविष्यानागतान्तरे प्राचेतसस्य दक्षस्य दौहित्रा मनवस्तु ये सावर्णानामतः पञ्च चत्वार परमर्षिजाः संज्ञापुत्रस्तु सावर्ण एको वैवस्वतस्तथा ज्येष्ठः संज्ञासुतो नाम मनुर्वैवस्वतः प्रभुः वैवस्वतेऽन्तरे प्राप्ते समुत्पत्तिस्तयो शुभा चतुर्दशैते मनवः कीर्तिता कीर्तिवर्धनाः वेदे श्रुतौ पुराणे च सर्वे ते प्रभविष्णवः प्रजानां पतयः सर्वे भूतानां पतयः स्थिताः तैरियं पृथिवी सर्वा सप्तद्वीपा सपर्वता पूर्णं युगसहस्रं वै परिपाल्य नरेश्वरैः
प्रजाभिस्तपसा चैव विस्तरं तेषु वक्ष्यते। चतुर्दशैव ते ज्ञेयाः सर्गा स्वायम्भुवादयः। मन्वन्तराधिकारेषु वर्तन्ते च सकृत् विनिवृत्ताधिकारास्ते महर्लोकं समाश्रिताः। समतीतास्तु एतेषाम् अष्टौ षष्ठास्तथा परे। पूर्वेषु साम्प्रतश्चायं शान्तिर्वैवस्वतः प्रभुः। ये शिष्टास्तान् प्रवक्ष्यामि सह देवर्षि दानवैः। सह प्रजा निसर्गेण सर्वांस्त्वनागतान् द्विजान्। वैवस्वत निसर्गेण तेषां ज्ञेयस्तु विस्तरः। अन्यूनानातिरिक्तास्ते यस्मात् सर्वे विवस्वतः। पुनरुक्ता बहुत्वात्तो वक्ष्येन तेषु विस्तरम्। मन्वन्तरेषु भाव्येषु भूतेष्वपि तथैव च। कुले कुले निसर्गास्तु तस्माद् भूयो विभागशः। तेषामेव हि शिष्टार्थं विस्तरेण क्रमेण च। दक्षस्य कन्या धर्मिष्ठा सुव्रता नाम विश्रुता। सर्वकन्यावशिष्टा तो श्रेष्ठा धर्मपरासुता। गृहीत्वा तां पिता कन्यां जगाम ब्रह्मणोऽन्तिके। वैराजस्तमोपासीनं धर्मेण च भवेन च। भवधर्म समीपस्थं दक्षं ब्रह्माभ्यभाषत। दक्षकन्या तवेयं वै जनयिष्यति सुव्रता। चतुरो वै मनोन्पुत्रांश्चातुर्वर्ण्यकराण्डुभान्। ब्रह्मणो वचनं श्रुत्वा दक्षो धर्मो भवस्तदा। तां कन्या मनसा जग्मुस्त्रयस्ते ब्रह्मणा सह। सत्याभेद्यायिनां तेषां सद्य कन्या व्यजायत। सदृशाणुरूपांस्तेषांश्चतुरो वै कुमारकान्। सदृशाणुरूपांस्तेषां चतुरो वै कुमारकान्। संसिद्धा कार्यकरणे सम्भूतास्ते श्रियान्वितः। उपभोगसमर्थैश्च सद्यो जाते शरीरकैः। ते दृष्ट्वा तान् स्वयं बुद्धा ब्रह्मा व्याहारिणस्तदा। संरब्धा वै व्यकर्षन्त मम पुत्रो ममेत्युत। अभिध्यानान् मनोत्पन्नान् ऊचुर्वैते परस्परम्। यो यस्य वपुषा तुल्यो भजतां सतु तं सुतम्। यस्य यः सदृशश्चापि रूपे वीर्ये च नामतः। तं गृह्णातु सुभद्रं वो वर्णतो यस्य यः समः। ध्रुवं रूपं पितुः पुत्रः सोऽनुरुध्यते सर्वदा। तस्मादात्मसमः पुत्रः पितुर्मातुश्च जायते। एवं ते समयं कृत्वा
सवर्णान् जगृहुः सुतान् यस्मात् सवर्णास्तेषां वै ब्रह्मादीनां कुमारकाः सवर्णामणवस्तस्मात् सवर्णत्वं हि ते यतः मननान् माननाच्चैव तस्मात् ते मनवस्मृताः चाक्षुषस्यान्तरेति ते प्राप्ते वैवस्वतस्य रुचे प्रजापते पुत्रो रौच्यो नामाभवत्सुतः भूत्यामुत्पादितो यस्तु भौत्यो नामाभवत्सुतः वैवस्वतेऽन्तरे राजा द्वौ मणुतो विवस्वतोः वैवस्वतो मणुर्यश्च सावर्णो यश्च विश्रुतः ज्येष्ठसंज्ञासुतो विद्वान् मणुर्वैवस्वतः प्रभुः सवर्णाया सुतश्चान्यः स्मृतो वैवस्वतो मणुः सवर्णामणावो ये च चत्वारस्तु महर्षिजाः तपसा सम्भृतात्मानः स्वेषु मन्वन्तरेषु वै भविष्येषु भविष्यन्ते सर्वकार्यार्थसाधकाः प्रथमं मेरु सवर्णेर्दक्षपुत्रस्य वैमनोः पुत्रा मरीचे गर्भाश्च सुशर्माणश्च ते त्रयः सम्भूताश्च महात्मानः सर्वे वैवस्वतेऽन्तरे दक्षपुत्रस्य पुत्रास्ते रोहितस्य प्रजापतेः भविष्यस्य भविष्यस्तु एकैको द्वादशो गणः ऐश्वर्यसङ्ग्राहो राहो बाहुवशस्तथैव च पारा द्वादश विज्ञेया उत्तरांस्तु निबोधत वाजियो वाजिजिच्चैव प्रभृतिश्च ककुद्यथ दधिक्रावाय पक्वाश्च प्रणीतो विजयो मधुः तेजस्मान्नथ वो द्वौतो द्वादशैते मरीचयः सुशर्माणस्तु वक्ष्यामि नामतस्तु निबोधत वर्णस्तथाप्यङ्गविश्वो मुरण्यो व्रजनो मतः अमितो द्रवकेतुश्च जम्बोस्ताजस्र शक्रकाः सोणेमिर्द्युतपाश्चैव सुशर्माण प्रकीर्तिताः तेषामिन्द्रस्तदा भाव्यो ह्यद्भुतो नाम नामतः स्कन्दः सोम प्रतीकाशः कार्तिकेयस्तु पावकः माघातिथिश्च पौलस्त्यो वसु काश्यप एव च ज्योतिष्मान् भार्गवश्चैव द्युतिमानङ्गिरास्तथा वसितश्चैव वासिष्ठ आत्रेयो हव्यवाहनः सुतपा पौलवश्चैव सप्तैते रोहितान्तरे धृतिकेतु दीप्तिकेतु शापहस्ता निरामयः पृथुश्रवास्तथा नाको भूरिद्युम्नो बृहद्रथः प्रथमस्य तु सवर्णेर्नवपुत्र
पुत्रा प्रकीर्तिताः। दशमे त्वतः पर्याये धर्मपुत्रस्य वैमनोः। द्वितीयस्य तु सावर्णेर्भाव्यस्यैवान्तरे मनोः। सुकामना विरुद्धाश्च द्वावेव तु गणौ स्मृतौ। द्विषेवन्तश्च ते सर्वे शतसंख्याश्च ते समाः। प्राणानायच्छत प्रोक्ता ऋषिभिः पुरुषेषु वै। देवास्ते वै भविष्यन्ति धर्मपुत्रस्य वैमनोः। तेषामिन्द्रस्तथा विद्वान् भविष्य शान्तिरुच्यते। हविष्मान् पौलः श्रीमान् सुकीर्तिश्चापि भार्गवः। आपो मूर्तिस्तथा त्रेयो वसिष्ठश्चापि यस्मृतः। पौलस्य प्रतिपश्चापि नाभागश्चैव काश्यपः। अभिन्युश्चाङ्गिरसः सप्तैते परमर्षयः। सुक्षेत्रश्चोक्तमौजाश्च भूरिशेनश्च वीर्यवान्। शतानीको निरामित्रो वृषसेनो जयद्रथः। भूरिद्युम्न सुवर्चाश्च दशैते मानवा स्मृताः। एकादशे तु पर्याये सावर्णे वै तृतीयके। निर्माणरतयो देवाः कामजा वै मनोजवाः। गणास्त्वेते त्रयख्याता देवतानां महात्मनाम्। एकैकं 30तेषां गणास्तो त्रिदिवौकसाम्। मासस्याहानि 30 यानि वै कवयो विदुः। निर्माणरतयो देवा रात्रयस्तु विहङ्गमाः। गणास्ते वै त्रयप्रोक्ता देवतानां भविष्यति। मनोजवा मुहूर्तास्तु एते देवा प्रकीर्तिताः। एते हि ब्रह्मणपुत्रा भविष्यामनवस्मृताः। तेषामिन्द्रो वृषो नाम भविष्यसुरराट्ततः। तेषां सप्तर्षयश्चापि कीर्त्यमानान्निबोधत। हविष्मान् काश्यपश्चापि वपुष्मान्यश्च भार्गवः। वारुणिश्चैव चात्रेयो वासिष्ठो भग एव च। पुष्टिश्चाङ्गिरसो ज्ञेयः पौलस्त्यो निश्चरस्तथा। पौलहो अग्नितेजाश्च देवा ह्येकादशेन्तरे। सर्ववेगसुधर्मा च देवानीकपुरोवाः। क्षेमधर्मा गृहेषुश्च यादर्श पौण्ड्रको मतः। सावर्णस्य तु ते पुत्राः प्राजापत्यस्य वैमनोः। द्वादशे त्वथ पर्याये रुद्रपुत्रस्य वैमनोः। चतुर्थे ऋतो सावर्णे देवास्तस्यान्तरे शृणु। पञ्चैव तु गणा प्रोक्ता देवतानामनागताः।
हरितारोहिताश्चैव देवासु मनसस्तथा सुकर्माण सुपाराश्च पञ्चदेव गणा स्मृताः ब्रह्मणो मानसा ह्येते एकैको दशको गणः अरुन्तेजो हरिश्चैव विद्वान् यश्च सहस्रशः पर्वतानुचरश्चैव ह्यपुंसुश्च मनोजवः ऊर्जा स्वाहा स्वधातारा दशैते हरिता स्मृताः तपोजानिर्भृतिश्चैव वाचा बन्धुश्च यस्मृतः रजश्चैव तो राजश्च स्वर्णपादस्तैव च व्युष्टिर्विधिश्च वै देवो दशैते रोहिता स्मृताः उषिताद्यास्तु ये देवास्त्रयस्त्रिंशत् प्रकीर्तिताः देवांसो मनसो विद्धि सुकर्माणो निबोधत सुपर्वा वृषभपृष्ठः ऋषिद्युम्नो विपश्चितः विक्रमश्च क्रमश्चैव निभृतकान्त एव च एते सुकर्मणो देवाः सुतांश्चैषां निबोधत वैयोदितस्तथा ज्येष्ठो वर्चस्वी द्युतिमान् हविः शुभो हविकृतात् प्राप्तिर्व्यापृतो दशमस्तथा सुपारा मानसास्त्वेते देवा वै सम्प्रकीर्तिताः तेषामिन्द्रस्तु विज्ञेय ऋतधामा महायशाः कृतिर्वसिष्ठपुत्रस्तु ह्यत्रेयसुतपस्तथा तपोमूर्तिश्चाङ्गिरसस्तपस्वी काश्यपस्तथा तपोशयान पौलस्त्यः पुलहश्च तपोरतिः भार्गव सप्तमस्त्वेषां विज्ञेयस्तु तपोमतिः एते सप्तर्षयः सिद्धा अन्ये सावर्णिकेन्तरे देववाणोपदेवश्च देवश्रेष्ठो विदूरतः मित्रवान् मित्रबिन्दुश्च मित्रसेनो ह्यमित्रः मित्रबाहुस्वर्चाश्च मित्रबाहुसुवर्चाश्च द्वादशैते मनोसुताः त्रयोदशे तु पर्याये भाव्यारौच्यान्तरे पुनः त्रय एव गणा प्रोक्ता देवानां तु स्वयंभुवा ब्रह्मणो मानसपुत्रास्ते हि सर्वे महात्मनः सुत्रामाण सुधर्माणः सुकर्माणश्च ते त्रयः त्रिदशानां गणा प्रोक्ता भविष्या सोमपायिनः त्रयस्त्रिंशत् देवतायाः प्राभविष्यन्त याज्ञिकैः आज्येन पृषदाज्येन ग्रहश्रेष्ठेन चैव हि देवैर्देवास्त्रयस्त्रिंशत् पृथक्त्वेन निबोधत सूत्रामाण प्रयाज्यास्तु ह्याद्याज्यास्तु सम्प्रतम्
सुकर्मणोऽनुयाज्यास्तु पृषदाज्याशेनस्तु ये उपयाज्या सुधर्माण एते देवा प्रकीर्तिताः दिवस्पतिर्महासत्त्वस्तेषामिन्द्र भविष्यति पुलाहात्मज पुत्रास्ते विज्ञेयास्तु रुचे सुताः अंगिराश्चैव द्रुतिमान् पौलस्त्यपत्यवांस्तु सः पौलहस्तत्त्वदर्शी च भार्गवश्च निरुत्सकः निष्प्रकम्पस्तथा त्रेयो निर्मोहः कश्यपस्तथा स्वरूपश्चैव वासिष्ठः सप्तैते तु त्रयोदशे चित्रसेनो विचित्रश्च तपोधर्मधृतो भवः अनेकक्षत्रबद्धश्च सुरसो निर्भयप्रुतः रौच्यस्यैते मनोपुत्रा ह्यन्तरे तु त्रयोदशे चतुर्दशे तु पर्याये बौद्धस्याप्यन्तरे मनोः देवतानां गणा पञ्च प्रोक्ता ये तु भविष्यति चाक्षुषाश्च कनिष्ठाश्च पवित्रा भाजरास्तथा वाचा वृद्धाश्च इत्येते पञ्चदेव गणा स्मृताः सप्तैव तांस्तान् भागांश्च विद्धि चाक्षुष संज्ञकान् बृहदाद्यानि सामानि कनिष्ठान् सप्त तान् विदुः सप्तलोका परित्रास्ते भाजिरा सप्त सिन्धवः वाचा वृद्धान् ऋषीन् विद्धि मनो स्वायम्भुवस्य वै सर्वे मन्वन्तरेन्द्राश्च विज्ञेयास्तुल्यलक्षणाः तेजसा तपसा बुद्ध्या बलश्रुतपराक्रमैः त्रैलोक्ये यानि सत्त्वानि गतिमन्ते ध्रुवाणि च सर्वशः स्वैर्गुणैस्तानि इन्द्रास्ते भवन्ति वै भूतापवादिनो हृष्टा मध्यस्था भूतवादिनः भूतानुवादिनः सक्तास्त्रयो वेदा प्रवादिनाम् अग्निद्रकाश्यपश्चैव पौलस्त्यो मागधश्च यः भार्गवो ह्यग्निबाहुश्च शुचिराङ्गिरसस्तथा ओजस्वी सुबलश्चैव बौत्यस्यैते मनोसुताः सवर्णा मनवो ह्येते चत्वारो ब्रह्मणसुताः एको वैवस्वतश्चैव सवर्णो मनोरुच्यते रौच्यो भौत्यश्च यौ तौ तु मनोपौलः भार्गवो भौत्यस्यैवाधिपत्येतो पूर्णकल्पस्तु पूर्यते सोतोवाच निःशेषेषु च सर्वेषु तदा मन्वन्तरेष्विह अन्तेनेकयुगे तस्मिन् क्षीणे संहार उच्यते सप्तैते भार्गवा देवा अन्ते मन्वन्तरे तदा भुक्त्वा त्रैलोक्य मध्यस्था
युगाख्यां ह्येकसप्ततिं पितृभिर्मनोभिश्चैव सार्धं सप्तर्षिभिस्तु ये यज्वानश्चैव तेऽप्यन्ये तद्भाक्ताश्चैव ते सह यज्वानश्चैव तेऽप्यन्ये तद्भाक्ताश्चैव तैः सह महर्लोकं गमिष्यन्ते त्यक्त्वा त्रैलोक्यमीश्वराः ततस्तेषु गतेषूर्ध्वं क्षीणे मन्वन्तरे तदा अनाधारमिदं सर्वं त्रैलोक्यं वै भविष्यति ततस्तानानि शून्यानि स्थानिनां तानि वै द्विजाः प्रभ्रश्यन्ते विमुक्तानि तारारुक्षग्रहैस्तथा ततस्तेषु व्यतीतेषु त्रैलोक्यस्येश्वरेष्विह तेन्द्राष्टेषु महर्लोकं यस्मिंस्ते कल्पवासिनः जिताद्याश्च गणा ह्यत्र चाक्षुषान्ताश्चतुर्दश मन्वन्तरेषु सर्वेषु देवास्ते वै महोजसः ततस्तेषु गतेषूर्ध्वं सायोज्यं कल्पवासिनाम् समेत्य देवास्ते सर्वे प्राप्ते संकलने तदा महर्लोकं परित्यज्य गणास्ते वै चतुर्दश सशरीराश्च श्रूयन्ते जनलोकं सहानुगाः एवं देवेष्वतीतेषु महर्लोकाज्जनं प्रति भूतादिष्वशिष्टेषु स्थावरान्तेषु चाप्युत शून्येषु लोकस्थानेषु महान्तेषु भूरादिषु देवेषु च गतेषूर्ध्वं सायोज्यं कल्पवासिनाम् संहृत्य तंस्ततो ब्रह्मा देवर्षि पितरो दानवान् संस्थापयते वैसर्गं महद्दृष्ट्या युगक्षये तत्र युगसहस्रान्तम् अहर्यद्ब्रह्मणो विदुः रात्रिं युगसहस्रान्ताम् अहोरात्रविदो जनाः नैमित्तिक प्राकृतिको यश्चैवात्यन्तिकोत्ततः त्रिविधः सर्वभूतानाम् इत्येष प्रतिसञ्चरः ब्राह्मो नैमित्तिकस्तस्य कल्पदाः प्रसंयमः प्रतिसर्गे तु भूतानां प्रकृतकरणक्षयः ज्ञानाच्चात्यन्तिकप्रोक्तः कारणानाम सम्भवः ततः संहृत्य तान् ब्रह्मा देवांस्त्रैलोक्यवासिनः आहरन्ते प्रकुरुते सर्गस्य प्रलयं पुनः सुषुप्सुर्भगवान् ब्रह्मा प्रजा संहरते तदा ततो युगसहस्रान्ते सम्प्राप्ते च युगक्षये तत्रात्मस्था प्रजा कर्तुं प्रपेदे स प्रजापतिः तथा भवत्यनावृष्टेस्तदा सा शतवार्षिकी तथा यान्यल्पसाराणि सत्त्वानि पृथिवीतले
तान्येवात्र प्रलीयन्ते भूमित्वमुपयान्ति च सप्तरश्मिरथो भूत्वा युधि तिष्ठद्विभावसुः असह्य रश्मिर्भगवान् पिबन्नम्भो घभस्तिभिः हरितारश्मयस्तस्य दीप्यमानास्तु सप्तभिः भूय एव विवर्तन्ते व्याप्नुवन्तो वनं शनैः भौमं काष्ठं धनं तेजो वृषमद्भिस्तु दीप्यते तस्मादुदकं सूर्यस्य तपतोतिः कथ्यते नावृष्ट्या तपते सूर्यो नावृष्ट्या परिविश्यते नावृष्ट्या परे चिन्वन्ते वारिणा दीप्यते रविः तस्मादपिबन्या वै दीप्यते रविरम्बरे तस्य ते रश्मयः सप्त पिबन्त्यम्भो महार्णवात् तेनाहारेण सन्दीप्तः सूर्यः सप्त भवत्युत ततस्ते रश्मयः सप्त सूर्यभूताश्चतुर्दिशम् चतुर्लोकमिमं सर्वं दहन्ति शिखेनस्तदा प्राप्नुवन्ति च भाभिस्तु ह्यूर्ध्वं चाधश्च रश्मिभिः दीप्यन्ते भास्करा सप्त युगान्ताग्नि प्रतापिनः ते वारिणा च सन्दीप्ता बहुसहस्ररश्मयः कंसमावृत्य तिष्ठन्ते निर्दहन्तो वसुन्धराम् ततस्तेषां प्रतापेन दह्यमाना वसुन्धरा साध्रिनद्यर्णवा पृथ्वी विस्नेहा समपद्यत दीप्ताभिः सन्तताभिश्च चित्राभिश्च समन्ततः अधश्चोर्ध्वश्च तिर्यक्च समृद्धं सूर्यरश्मिभिः सूर्याग्नीनां प्रवृद्धानां संसृष्टानां परस्परम् एकत्वमुपयातानाम् एकज्वालं भवत्युत सर्वलोकप्रणाशं च सोऽग्निर्भूत्वा तु मण्डली चतुर्लोकमिदं सर्वं निर्दहत्याशु तेजसा ततः प्रलीयते सर्वं जङ्गमं स्थावरं तदा निर्वृक्षा निस्तृणा भूमिः कूर्मपृष्ठः समा भवेत् अम्बरीशमिव भाति सर्वं मारीषितं जगत् सर्वमेव तदर्चिर्भिः पूर्णं जज्वाल्यते नभः पाताले यानि भूतानि महोदधिगतानि च ततस्तानि प्रलीयन्ते भूमित्वमुपयान्ति च द्वीपाश्च पर्वताश्चैव वर्षाण्यथ महोदधिः सर्वं तद्भस्मसाच्चक्रे सर्वात्मा पावकस्तु सः समुद्रेभ्यो नदीभ्यश्च पातालेभ्यश्च सर्वतः पिबन्नपः समिद्धोऽग्निः पृथिवीमाश्रितो ज्वलन् ततः संवर्तकशैलान् अतिक्रम्य महांस्तथा
लोकान् संहरते दीप्तो घोरसंवर्तकोणलः ततः स पृथिवीं भित्त्वा रसातलमशोषयत् निर्दह्यतांस्तो पातालान् नागलोकमतादहत् अधस्तात् पृथिवीं दग्ध्वा ह्योर्ध्वं स दहते दिवम् योजनानां सहस्राणि ह्ययूतान्यर्बुदानि च उदतिष्ठञ्चेकास्तस्य बहव्य संवर्तकस्य तो गन्धर्वांश्च पिशाचांश्च समहोरग राक्षसान् तदा दहति सन्दीप्तो गोलकं चैव सर्वशः भूर्लोकन्तो भुवर्लोकं स्वर्लोकं च महस्तथा घोरं दहति कालाग्निरेवं लोकचतुष्टयम् व्याप्तेषु तेषु लोकेषु तिर्यगूर्ध्वमताग्निना तत्तेजसमनुप्राप्तं कृत्स्नं जगदिदं शनैः अयो गुडनिभं सर्वं तदा ह्येवं प्रकाशते ततो गजकुलाकारास्तडिद्भिः समलङ्कृताः उत्तिष्ठन्ते तदा घोरा व्योम्नि संवर्तकाघनाः केचिन्नीलोत्पलश्यामाः केचित् कुमुदसन्निभाः केचित् वैदूर्यसङ्काशा इन्द्रनीलनिभापरे शङ्खकुन्दनिभाश्चान्ये जात्यञ्जननिभास्तथा धूम्रवर्णा घना केचित् केचित् पीतापयोधराः केचित् रासभवर्णाभा लाक्षारक्तनिभास्तथा मनःशिलाभास्त्वपरे कपोताभास्तथाम्बुदाः इन्द्रगोपनिभा केचित् उत्तिष्ठन्ति घनादिवि केचित् पुरधराकाराः केचित् गजकुलोपमाः केचित् पर्वतसङ्काशाः केचित् स्थलनिभाघनाः कुण्डागारनिभा केचित् केचिन्मीनकुलोपमाः बहुरूपा घोररूपा घोरस्वरनिनादिनः तदा जलधरा सर्वे पूरयन्ति नभस्थलम् ततस्ते जलदा घोरा नवीना भास्करात्मिकाः सप्तधा संवृतात्मानस्तमग्निं शमयन्त्युत ततस्ते जलदा वर्षं मुञ्चन्ति च महोद्यमम् सुघोरमशिवं सर्वं नाशयन्ति च पावकम् प्रवृष्टैश्च तथात्यर्थं वारिभिः पूर्यते जगत् अद्भिस्तेजोभिभूतं च तदाग्नि प्राविशत्यपः नष्टे चाग्नौ वर्षशते पयोदापाकसम्भवाः प्लावयन्ति जगत्सर्वं बृहज्जालपरिस्रवैः धाराभिः पूरयन्तीमं चोद्यमाना स्वयंभुवा अन्ये तु सलिलौघैस्तो वेलामभिर्भवन्त्यपि साद्रिर्द्वीपान्तरं पृथ्वी ह्यद्भिः सञ्चाद्यते तदा
तस्य वृष्ट्या च तोयं तत्सर्वं हि परिमण्डितम् प्रविशत् युद्धतो विप्राः पीतं सूर्यस्य रश्मिभिः प्रविशत् युदधौ विप्राः पीतं सूर्यस्य रश्मिभिः आदित्यरश्मिभिः पीतं जलमभ्रेषु तिष्ठति पुनः पतति तद्भूमौ तेन पूर्यन्ति चार्णवाः ततः समुद्रा स्वां वेलां परिक्रामन्ति सर्वशः पर्वताश्च विशीर्यन्ते मही चाप्सो निमज्जति ततस्तो सहसोद्भ्रान्तः पयोदांस्तान्नभस्थले संवेष्टयति घोरात्मा दिवि वायुः समन्ततः तस्मिन् कारणवे घोरे नष्टे स्थावर जंगमे पूर्णे युगसहस्रे वै निःशेष कल्प उच्यते अताम्भसावृते लोके प्राहुरे कार्णवं बुधाः अथ भूमितलं कञ्च वायुश्चैकार्णवे तदा नष्टे भावे वलीनं तत्प्राज्ञायत न किंचन पार्थिवास्त्वत सामुद्रा आपो हैमाश्च सर्वशः प्रसरन्त्यो व्रजन्त्येकं सलिलाख्यां भजन्त्युत आगता गतिकं चैव तदा तत्सलिलं स्मृतम् प्रच्चाद्य तिष्ठति महीम् अर्णवाक्यं च तज्जलम् आभान्ते यस्मात्ता भावेर्घाशब्दव्याप्ति दीप्तिषु भस्म सर्वमनुप्राप्य तस्मादम्भो निरुच्यते नानात्वे चैव शीघ्रे च धातुर्वै अर उच्यते एकार्णवे तदा यो वै न शीघ्रास्तेन तानराः तस्मिन् युग सहस्रान्ते दिवसे ब्रह्मणो गते तावन्तं कालमेवं तो भवत्येकार्णवं जगत् तदा तो सर्वव्यापारा निवर्तन्ते प्रजापतेः एवमेकार्णवे तस्मिन्नष्टे स्थावर जंगमे तदा स भवति ब्रह्मा सहस्राक्ष सहस्रपात् सहस्रशीर्षा सुमना सहस्रपात् सहस्रचक्षुर्वदनः सहस्रवाक् सहस्रबाहु प्रथम प्रजापते त्रयीपतेय पुरुषो निरुच्यते आदित्यवर्णो भुवनस्य गोप्ता ह्यपूर्व एक प्रथमस्तु राशाट् हिरण्यगर्भ पुरुषो महान् वै सम्पद्यते वै तमसः परस्तात् चतुर्युग सहस्रान्ते सर्वसलिलप्लुते सुषुप्सुरप्रकाशां स्वां रात्रिं तु कुरुते प्रभुः चतुर्विधा यदाशेते प्रजा सर्वाण्डमण्डिताः पश्यन्ते तं महात्मानं कालं सप्त महर्षयः जनलोक विवर्तन्त तपसा लब्ध चक्षुषः
भृग्वादयो महात्मानः पूर्वे व्याख्यातलक्षणाः सत्यादीन् सप्तलोकान् वै ते हि पश्यन्ति चक्षुषा ब्रह्माणं ते तु पश्यन्ते महाभ्राम्येषु रात्रिषु सप्तर्षय प्रपश्यन्ते सुप्तकालं स्वरात्रिषु कल्पानां परमेष्टित्वात् तस्मादाद्य स पट्यते स यष्टा सर्वभूतानां कल्पादिषु पुनः पुनः एवमावेशयित्वा तु स्वात्मन् एव प्रजापतिः अथात्मने महातेजाः सर्वमादाय सर्वकृत् ततस्ते वसते रात्रिं तमस्ये कर्णवे जले ततो रात्रिक्षये प्राप्ते प्रतिबुद्ध प्रजापतिः मनसि सृक्षया युक्तं सर्गाय निदधे पुनः एवं स लोके निर्वृत्ते उपशान्ते प्रजापतौ ब्रह्मणैमित्तिके तस्मिन् कल्पिते वै प्रसंयते ब्रह्मणैमित्तिके तस्मिन् कल्पिते वै प्रसंयमे देहैर्वियोग सत्त्वानां तस्मिन् वै कृष्णश स्मृतः ततो दग्धेषु भूतेषु सर्वेष्वादित्यरश्मिभिः देवर्षि मनोवर्येषु तस्मिन् संकलने तदा गन्धर्वादीनि सत्त्वानि पिशाचान्तानि सर्वशः कल्पादावप्रतप्तानि जनमेवाश्रयन्ति वै तिर्यग्योनीनि सत्त्वानि नारकेयानि यान्यपि तदा तान्यपि दग्धानि धूतपापानि सर्वशः जने तान्युपपद्यन्ते यावत् सम्प्लवते जगत् व्युष्टायान्तो रजन्यांतो ब्रह्मणे व्यक्तयोनये जायन्ते हि पुनस्तानि सर्वभूतानि कृष्णशः ऋषयो मनवो देवाः प्रजा सर्वाश्चतुर्विधाः तेषामप्येह सिद्धानां निधनोत्पत्तिरुच्यते यथा सूर्यस्य लोकेऽस्मिन् उदयास्तमनं स्मृतम् तथा जन्म निरोधश्च भूतानामिह दृश्यते आभूत संप्लवात् तस्मात् भव संसार उच्यते यथा सर्वाणि भूतानि जायन्ते हि वर्षास्विह स्थावरादीनि सत्त्वानि कल्पे कल्पे तथा प्रजाः यथार्थावृत्तो लिंगानि नानारूपाणि पर्यये यथार्थावृतो लिंगानि नानारूपाणि पर्यये दृश्यन्ते तानि तान्येव तथा ब्रह्मात्तरात्रिषु प्रत्याहारे च सर्गे च गतिमन्ते ध्रुवाणि च निष्क्रमन्ते विशन्ते च प्रजाकारं प्रजापतिम् ब्रह्माणं सर्वभूतानि महायोगं महेश्वरम् संसृष्टा सर्वभूतानां कल्पादिषु पुनः पुनः
व्यक्ताव्यक्तो महादेवस्तस्य सर्वमिदं जगत् येनैव सृष्टा प्रथमं प्रयाता आपो हि मार्गेण महीतलेऽस्मिन् पूर्वप्रयातेन तथा ह्यपोण्यात् तेनैव तु संव्रजन्ते यथा शुभेन त्वशुभेन चैव तत्रैव विवर्तमानाः मर्त्यास्तु देहान्तर भावितत्वात् रवेर्वशादूर्ध्वमदश्चरन्ति ये चापि देवा मनवः प्रजेशा अन्येऽपि ये स्वर्गगताश्च सिद्धाः सद्भाविताख्याते वशाच्च धर्म्याः पुनर्निसर्गेण भवन्ति सत्त्वाः अत ऊर्ध्वं प्रवक्ष्यामि कालमाभूत सम्प्लवम् मन्वन्तराणि यानि स्योर्व्याख्यातानि मया द्विजाः सह प्रज्ञानि सर्गेण सह देवैश्चतुर्दश संयुगाख्या सहस्रं तु सर्वाण्येवान्तराणि वै अस्या सहस्रे द्वे पूर्णे निःशेषकल्प उच्यते एतद् ब्राह्ममहो ज्ञेयं तस्य संख्यां निबोधत निमेषस्तुल्यमात्रा हि कृतो लघ्वक्षरेण तु मानुषाक्षि निमेषास्तु काष्ठा पञ्चदश स्मृता लवक्षणास्तु पञ्चैव विंशत्काष्ठातो ते त्रयः प्रस्थसप्तोदकाश्चैव अधिकास्तु लवस्मृतः लवस्त्रिंशत्कला ज्ञेया मुहूर्तस्त्रिंशत्कलाः मुहूर्तास्तु पुनस्त्रिंशत् अहोरात्रमिति स्थितिः अहोरात्रं कलानां तु व्यधिकानि शतानि षट् ताश्चैव संख्यया ज्ञेयं चन्द्रादित्य गतिर्यथा निमेषादश पञ्चैव काष्ठास्तास्त्रिंशत्कला त्रिंशत्कला मुहूर्तस्तु दश भागकला स्मृता चत्वारिंशत्कलानां तु मुहूर्त इति संज्ञितः मुहूर्ताश्च लवाश्चापि प्रमाणज्ञै प्रकल्पिताः तत्स्थाने नाम्भसाश्चापि फलान्यथ त्रयोदश मागधेनैव मानेन जलप्रस्थो विधीयते एते चाप्युदकप्रस्थाश्चत्वारो नालिको धटः हेममाशे कृतश्चिद्रैश्चतुर्भिश्चतुरङ्गुलैः समाहणे च रात्रौ च मुहूर्तो वै द्विनालिकैः रवेर्गति विशेषेण सर्वेषु नृषु नित्यशः अधिकं 600 पञ्चकलानां प्रविधीयते तदहर्मानुषं ज्ञेयं नक्षत्रं तु दशाधिकं सावनेन तो मासेन ह्यब्दोऽयं मानुषस्मृतः एतद्दिव्यमहोरात्रम् इति शास्त्रविनिश्चयः आह्नानेन तो या संख्या
अह्नानेन तो या संख्या मासवयन वार्षिकी तदा बद्धमिदं ज्ञानं संज्ञाया ह्युपलक्ष्यताम् कलानां सुपरिमाणात् काल इत्यभिधीयते यदहर्ब्रह्मण प्रोक्तं दिव्याकोटितो तत्स्मृता शतानां च सहस्राणि दशद्विगुणितानि च नवतिं च सहस्राणि तथैवान्यानि यानि तु एतच्छ्रुत्वा तु ऋषयो विस्मयं परमाद्भुतम् संस्थासंभजनं ज्ञानम् अपृच्छन्नन्तरं तदा ऋषयो ऊचुः सम्प्लावनस्य कालन्तो मानुषेणैव सम्मतम् मानेन श्रोतुमिच्छामः संक्षेपार्थपदाक्षरम् तेषां श्रुत्वा सेदेवस्तो वायुर्लोकहिते रतः संक्षेपाद् दिव्यचक्षुष्मान् प्रोवाच भगवान् प्रभुः एते रात्र्यहणि पूर्वं कीर्तिते त्विह लौकिके तासां संख्याय वर्षाग्रं भ्राम्यं वक्ष्मयम् अक्षये तासां संख्याय वर्षाग्रं भ्राम्यं वक्ष्मयाम्यहक्षये कोटिशतानि चत्वारि वर्षाणि मानुषाणि तो द्वात्रिंशच्चतः कोट्यः संख्याता संख्यया द्विजैः तथा शतसहस्राणि एकोननवतिः पुनः अशीतिश्च सहस्राणि एष कालप्लवस्य तु मानुषाख्येन संख्यातः कालो ह्यभूत संप्लवः सप्तसूर्यास्तदाग्रेषु तदा लोकेषु तेषु वै महाभूतेषु लीयन्ते प्रजा सर्वाश्चतुर्विधाः सलिलेनाप्लुते लोके नष्टे स्थावर जंगमे विनिवृते च संहारे उपशान्ते प्रजापतौ निरालोके प्रदग्धे तु नैषेन तु समावृते ईश्वराधिष्ठिते ह्यस्मिंस्तदा हे कारणवे तदा तावदे कारणवो ज्ञेयो यावदासीदः प्रभोः रात्रिस्थो सलीलावस्था निवृत्तौ चाप्यः स्मृतम् अहोरात्रस्तथैवास्य क्रमेण परिवर्तते आभूत संप्लवो ह्येष अहोरात्र स्मृत प्रभोः त्रैलोक्ययानि सत्त्वानि गतिमन्ते ध्रुवाणि च आभूतेभ्यः प्रलीयन्ते तस्मादाभूत संप्लवः अग्रे भूत प्रजानान्तो तस्माद्भूत प्रजापतिः आभूत प्लवते चैव तस्मादाभूत संप्लवः शाश्वते चामृतत्वे च शब्दे चाभूत संप्लवः अतीता वर्तमानाश्च तथैवानागता प्रजाः दिव्य संख्या प्रसंख्याता ह्यपरार्ध गुणीकृता परार्ध द्विगुणं चापि परमायु प्रकीर्तितम्
एतावान् स्थितिकालस्थो ह्यजस्येह प्रजापतेः स्थित्यन्ते प्रतिसर्गस्य ब्रह्मण परमिष्टिनः यथा वायु प्रवेगेन दीपार्चिरुपशाम्यति तथैवं प्रतिसर्गेण ब्रह्मा समोपशाम्यति तथा ह्यप्रतिसंसृष्टे महदादौ महेश्वरे महत्प्रलीयते व्यक्ते गुणसाम्यं ततो भवत् महत्प्रलीयते व्यक्ते गुणसाम्यं ततो भवेत् इत्येष च समाख्यातो मया ह्यभूत संप्लवः ब्रह्मणैमित्तिको ह्येष सम्प्रक्षालन संयमः समासेन समाख्यातो भूय किं वर्तयामि वः यै इदं धारयन्नित्यं शृणुयाद्वाप्य भीक्ष्णशः कीर्तनाच्श्रवणाच्चापि महतीं सिद्धिमाप्नुयात्। इति श्रीमहापुराणे आयुप्रोक्ते मन्वन्तरकथनं नाम 38 अध्यायः।